अथ चतुर्थं दशकं कल्यता मम कुरुष्व तावतीं कल्यते भवदुपासनं यया स्पष्टमष्टविधयोगचर्यया पुष्टयाशुतवतुष्टिमाप्नुया तव तुष्टिमाप्नुया ब्रह्मचर्यदृढतादिभिर्यमैः आप्लवादिनियमैश्च पाविताः कुर्महे दृढममी सुखासनं पङ्कजाद्यमपि वा भवत्पराः प्राणवायुमभियम्य निर्मला इन्द्रियाणि विषयादथापहृत्या स्महे भवदुपासनोन्मुखाः अस्फुटे वपुषिते प्रयत्नतो धारये मधिषणामुहुर्मुहुः तेन भक्तिरसमन्तरार्द्रताम् उद्वहेमभवदङ्घ्रिचिन्तकाः विस्फुटावयवभेदसुन्दरं त्वद्वपुस्सुचिरशीलनावशात् अश्रमं मनसि चिन्तयामहे ध्यानयोगनिरतास्त्वदाश्रयाः ध्यायतां सकलमूर्तिमीदृशीम् उन्मिषण्मधुरता सान्द्रमोदरसरूपमान्तरं ब्रह्मरूपमयि ते भासते स्थितिं त्वत्समाधिमयि विश्वनायक आश्रितः पुनरतः परिच्युतौ आरभेमहि च धारणादिकम् खमभ्यसननिर्भरो लसत् त्वत्परात्मसुखकल्पितोत्सवाः मुक्तभक्तकुलमौलिताङ्गताः सञ्चरेमशुक नारदादिवत् त्वत्समाधिविजये तु यः पुनः मङ्क्षुमोक्षरसिकः क्रमेण वा योगा वश्य मनिलं लिंगदेहमपि ही संत्यजन्नथो लीयते त्वयि परे निराग्रहः कुतुकी तुमुर्धतः साधमेव करणेर निरीयते अग्निवासरवलक्षपक्षगैः उत्तरायणजुषा च दैवतैः प्रापितो रविपदं भवत्परो मोदवान् ध्रुवपदान्तमीयते आस्थितोऽथमहरालये यदा शेषवक्त्रदहनोष्मणार्द्यते ईयते भवदुपाश्रयस्तदा वेधस पदमतः पुरैव वा तत्र वा तव पदेथवा वसन् प्राकृतप्रलय एतिमुक्ततां स्वेच्छया खलु पुरा विमुच्यते जगदण्डमोजसा तस्य च क्षितिपयो महो निलद्यो महत्प्रकृतिसप्तकावृतीः तत्तदात्मकथया विशं सुखी याति ते पदमनावृतं विभो अर्चिरादिगतिमीदृशीं व्रजन् विच्छुतिं न भजते जगत्पते सच्चिदात्मकभवद्गुणोदयान् उच्चरं तमनिलेश पाहि मां श्रीहरये नमः